नमः श्रीहाटकेश्वराय नमः आरक्तेन शरीरेण रक्तान्ताय तलोचनः महाभोगो कृताटूपः शङ्खाब्जकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशुकरोतु मे सुश्वेतेन तु देहेन सुश्वेतोत्पलशेखरः चारुभोगकृतटोपो हारचारुविभूषणः वासुकिर्णामनागेन्द्रु रुद्रपूजा परो महान् महापापं विषं हत्वा शान्तिमासु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसंपदा तेजसा चातिदीप्तेन ना कृतस्वस्तिकलाञ्चनः नागरा तक्षकः श्रीमन्नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषा अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कण्ठे रेकात्रयोपेतो गोरदंष्टायुधोद्यतः कर्कोटको महानागुविषदर्पबलान्वितः विषशास्त्राग्निसन्तापं हत्वा शान्ति मे पद्मवन्नेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरिपादार्चने रतः करोतु मे महाशान्तिं महापापविपक्षयं पुण्डरीकनिभेनापि देहेनामिततेजसा शङ्खशूलाब्जरुचुरैर्भूषितोर्मूध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनुर्धूतविषं घोरं शान्तिमासु करोतु मे श्यामेन देहभारेण श्रीमत्कमललोचनः विषदर्पबलोन्मत्तो ग्रीवाया मेखरेखया शङ्खपालः श्रिया दीप्तः महाविषं महापापौ हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्थकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेशो नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागा ये नागाः स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिताः पाताले ये स्थिता नागाः सर्वेऽप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्याः कुमारिकाः शिवभक्ताः सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनाश्रवणादपि न तं सन्ति न विषं क्रमते सदा चिन्तितं सिध्यते नित्यं तथा पापरिक्षयः सिद्धिमासु प्रयच्छन्ति सर्वविघ्नविवर्जिताः सर्वविघ्नविवर्जिताः <tell> श्रीगणेशाय नमः श्रीहाटकेश्वराय नमः आरक्तेन शरीरेण रक्तां तायतलोचनः महाभोगो कृताटोपः कृता अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा शान्तिमाशु करोतु मे सुश्वेतेन तु देहेन सुश्वेतोत्पलशेखरः चारुभोगकृततोपो हारचारुविभूषणः वासुकिर्नामनागेन्द्रु रुद्रपूजापरो महान् महापापं विषं हत्वा शान्तिमाशु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसंपदा तेजसा चातिदीप्तेन कृतस्वस्तिकलाञ्चनः नागराक्षकः श्रीमन्नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषा विशावः अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कण्ठे कर्कोटको महानागुविषदर्पबलान्वितः विषशास्त्राग्निसन्तापं हत्वा शान्ति करोतु मे पद्मवन्नेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरिपादार्चने रथः करोतु मे महाशान्तिं महापापविपक्षयं पुण्डरीकनिभेनापि देहेनामिततेजसा शङ्खशूलाव्यरुचुरैर्भूषितोर्मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः विनुर्धूतविषं घोरं शान्तिमासु करोतु मे श्यामेन देहभारेण विषदर्पबलून्मत्तो ग्रीवाया मेखरेखया शङ्खपालः श्रिया दीप्तः शिवपादाब्जपूजकः महाविषं महापापौ हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्थकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेशो नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम्

कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्याः कुमारिकाः शिवभक्ताः सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनाश्रवणादपि न तं सर्पाभिः सन्ति न विषं क्रमते सदा चिन्तितं सिध्यते नित्यं तथा पापपरिक्षयः सिद्धिमासु प्रयच्छन्ति सर्वविघ्नविवर्जिताः सर्वविघ्नविवर्जिताः श्रीगणेशाय नमः श्रीहाटकेश्वराय नमः आरक्तेन शरीरेण रक्तान्तायतलोचनः महाभोगो कृताटोपः शङ्खाव्यकृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविषं हत्वा करोतु मे सुश्वेतेन तु देहेन सुश्वेतोत्पलशेखरः चारुभोगकृतातोपो हारचारुविभूषणः वासुकिर्णामनागेन्द्रु रुद्रपूजा परो महान् महापापं विषं हत्वा शान्तिमासु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसंपदा तेजसा जातिदीप्तेन कृतस्वस्तिकलाञ्चनः नागरा तक्षकः श्रीमन्नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषा विशावह अतिकृष्णेन वर्णेन पुटो विकटमस्तकः कण्ठे रेकात्रयोपेतो गोरदंष्टायुधोद्यतः कर्कोटको विषदर्पबलान्वितः विषशास्त्राग्निसन्तापं हत्वा शान्ति मे पद्मवर्णेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरिपादार्चने रतः करोतु मे महाशान्तिम् महापापविपक्षयं पुण्डरीकनिभेनापि देहेनामिततेजसा शङ्खशूलाव्यरुचुरैर्भूषितोर्मूर्ध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः घोरम् शान्तिमा सु करोतु मे क्षामेन देहभारेण श्रीमत्कमलोचनः विषदर्पबलोन्मत्तो ग्रीवाया मेखरेखया शङ्खपालः श्रिया दीप्तः महाविषं महापापौ हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्धकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेशो नित्यं हरपरायणः अपहृज्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च येनागा नागा स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु येनागा नागा भूमिसंस्थिताः पातालेये स्थिता नागाः सर्वेप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्याः कुमारिकाः शिवभक्ताः सुमनसः शान्तिं कुर्वन्तु मे सदा यदिदं नागसंस्थानं कीर्तनाश्रवणादपि न तं सर्पाभिः सन्ति न विषं क्रमते सदा चिन्तितं सिध्यते नित्यं तथा पापपरिक्षयः सिद्धिमासु प्रयच्छन्ति सर्वविघ्नविवर्जिताः सर्वविघ्नविवर्जिता श्रीगणेशाय नमः श्रीहाटकेश्वराय नमः आरक्तेन शरीरेण रक्तां तलोचनः महाभोगो कृताटोपः शङ्खाब्कृतलाञ्छनः अनन्तो नागराजेन्द्रः शिवपादार्चने रतः महापापविसं हत्वा शान्तिमाशुकरोतु मे सुश्वेतेन तु देहेन सुश्वेतोत्पलशेखरः चारुभोगकृतटोपो हारचारुविभूषणः वासुकिर्नामनागेन्द्रु रुद्रपूजा करो महा महापापं विषं हत्वा शान्तिमासु करोतु मे अतिपीतेन देहेन विस्फुरद्भोगसंपदा तेजसा जातिदीप्तेन कृतस्वस्तिकलाञ्चनः नागरातक्षकः श्रीमन्नागकोट्या समन्वितः करोतु मे महाशान्तिं सर्वदोषा अतिकृष्णेन वर्णेन स्फुटो विकटमस्तकः कण्ठे रेकात्रयोपेतो घोरदंष्टायुधोद्यतः कर्कोटको महानागुविषदर्पबलान्वितः विषशास्त्राग्निसन्तापं हत्वा शान्ति मे पद्मवन्नेन देहेन चारुपद्मायते क्षणः पञ्चबिन्दुकृताभासो ग्रीवायां शुभलक्षणः ख्यातः पद्मो महानागो हरिपादार्चने रतः करोतु मे महाशान्तिम् महापापविपक्षयम् पुण्डरीकनिभेनापि देहेनामिततेजसा शङ्खशूलाव्यरुचुरैर्भूषितोर्मूध्नि सर्वदा महापद्मो महानागो नित्यं पशुपतौ रतः घोरम् शान्तिमासु करोतु मे श्यामेन देहभारेण श्रीमत्कमलोचनः विषदर्पबलोन्मत्तो ग्रीवाया मेखरेखया शङ्खपालः श्रिया दीप्तः महाविषं महापापौ हत्वा शान्तिं करोतु मे अतिगौरेण देहेन चन्द्रार्थकृतमस्तकः दीप्तभोगकृताटोपः शुभलक्षणलक्षितः कुलिको नागराजेशो नित्यं हरपरायणः अपहृत्य विषं घोरं करोतु मम शान्तिकम् अन्तरिक्षे च ये नागा ये नागाः स्वर्गसंस्थिताः गिरिकन्दरदुर्गेषु ये नागा भूमिसंस्थिताः पातालेये स्थिता नागाः सर्वेप्यन्ये समाहिताः रुद्रपादार्चने शान्ताः कुर्वन्तु मम शान्तिकम् नागिन्यो नागपत्न्यश्च तथा कन्याः कुमारिकाः शिवभक्ताः सुमनसः शान्तिं कुर्वन्तु मे यदि सदा यदिदं नागसंस्थानं कीर्तनाश्रवणादपि न तं सर्पाभिहिं सन्ति न विषं क्रमते सदा चिन्तितं सिध्यते नित्यं तथा पापपरिक्षयः सिद्धिमासु प्रयच्छन्ति सर्वविघ्नविवर्जिताः सर्वविघ्नविवर्जिताः इति नागशान्तिस्तोत्रं सम्पूर्णम्